ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಗಣೇಶ ಚತುರ್ಥಿಯ ಶುಭಾಶಯಗಳು ಅಂತ ಹೇಳ್ತಾ ಈ ವಿಡಿಯೋವನ್ನು ಶುರು ಮಾಡ್ತೇನೆ ಈ ಪಾವನ ದಿನ ನಾವು ಮಹಾಗಣಪತಿ ದೇವರ ಅದ್ಭುತ ಹಾಗೂ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ ಈ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಗಣಪತಿ ದೇವರ ಮುಂದೆ ಕೂತ್ಕೊಂಡು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದರೆ ಸಂಕಷ್ಟಗಳೆಲ್ಲ ನಾಶವಾಗುತ್ತವೆ ದೇಹಕ್ಕೆ ರಕ್ಷಣೆ ಸಿಗ್ತದೆ ಇಷ್ಟಾರ್ಥಗಳು ಈಡೇರುತ್ತವೆ ಮನೆಯಲ್ಲಿ ಶಾಂತಿ ತುಂಬಿರುತ್ತದೆ ಶೀಘ್ರದಲ್ಲಿ ಕಾರ್ಯಸಿದ್ಧಿಯಾಗುತ್ತದೆ ಮನೆಯಲ್ಲಿ ಜಗಳಗಳಿದ್ರೆ ಅದು ಬಗೆಹರಿಯುತ್ತದೆ ಮತ್ತು ಈ ಮಂತ್ರ ಮುಂದೆ ಬರುವ ಕಷ್ಟಗಳನ್ನು ಪರಿಹಾರ ಮಾಡ್ತದೆ ಇವತ್ತು ಗಣಪತಿ ದೇವರ ಪೂಜೆ ಮಾಡುವ ಸಮಯ ಬೆಳಿಗ್ಗೆ ಹನ್ನೊಂದು ಮೂರರಿಂದ ಒಂದು ಮೂವತ್ತ ನಾಲ್ಕರ ಮಧ್ಯದ ಸಮಯ ಇವತ್ತು ಗಣಪತಿ ದೇವರಿಗೆ ಇಪ್ಪತ್ತ ಒಂದು ಗರಿಕೆ ಹುಲ್ಲನ್ನು ಇಡಿ ಹಾಗೂ ಸಿಹಿ ಪದಾರ್ಥಗಳನ್ನು ನೈವೇದ್ಯಕ್ಕೆ ಅರ್ಪಿಸಿ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಗೌರಿ ಹಬ್ಬದ ಇನ್ನೊಂದು ಹೆಸರೇನು ಅಂತ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ ಗೌರಿ ತೃತೀಯ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ದೀಪಾ ಪಾಟೀಲ್ ದೀಪ ಅವರೇ ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ ಗಣಪತಿ ದೇವರು ಯಾವ ಗ್ರಂಥವನ್ನು ಬರೆದಿದ್ದಾರೆ ಎ ರಾಮಾಯಣ ಬಿ ಮಹಾಭಾರತ ಸಿ ಶ್ರೀಮದ್ ಭಾಗವತ ಪುರಾಣ ಡಿ ಶ್ರೀಮದ್ ಭಗವದ್ಗೀತೆ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಡಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಗಣೇಶ ಚತುರ್ಥಿ ವಿಶೇಷ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಗಣೇಶಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्राक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्राक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं एकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः देहमोहयुतं हेकदन्तः सोऽहं स्वरूपद्रक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः ॐ गणेशाय नमः